घोरकष्टोद्धारण स्तोत्रम् श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते
धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं। त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं। त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता। कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते। धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव। भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते। पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं।
त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते
त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत् श्रीपादश्रीवल्लभ त्वं सदैव श्रीदत्तास्मान् पाहि देवाधिदेव भावग्राह्यक्लेशहारिन् सुकीर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्राता योगक्षेमाकृत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते पापं तापं व्याधिमाथिं च दैन्यं भीतिं क्लेशं त्वं हरासु त्वदन्यं त्रातारं नो वीच्य ईशास्तजूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टादुद्धरास्मान्नमस्ते धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गतिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात् कष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्यो
लोकमङ्गलवर्धनं प्रपठेन्नियतो भक्त्या स श्रीदत्तप्रियो भवेत्। श्रीवासुदेवानन्द सरस्वती विरचितं श्रीदत्तात्रेयप्रार्थनास्तोत्रं सम्पूर्णम्।